जानन्तः सन्ति। अनुवादः कथं क्रियेत, अनुवादकरणसमये के बिन्दवः अस्माभिः ध्यातव्याः भवन्ति, तद्विषये भवन्तः इदानीम् अत्र पठन्तः सन्ति। वस्तुतः वाक्यानां काचित् प्रकृतिः भवति, तया प्रकृत्या वयं वाक्यानि निर्मामः। इदानीं वयं वाक्यानि कथं रच्यन्ते, वाक्यानां रचना कथं क्रियते, तद्विषये वयम् अत्र अभ्यासं किञ्चित् सम्यक् करिष्यामः। तत्र भवतामपि साहाय्यम् अपेक्षते। इत्युक्ते भवन्तः अधिकं वदन्ति, अहम् अत्यन्तं इत्युक्ते न्यूनं वदामि। भवतां व्याख्यानम् अधिकं भविष्यति, भवतां भाषणम् अधिकं भविष्यति। भवन्तः एव अस्य सत्रस्य वक्तारः सन्ति। स्पष्टं? वाक्यानि भवन्ति। सर्वप्रथमं वयं जानीमहे यत् कर्तृवाच्यम्, अनन्तरं कर्मवाच्यम्, अनन्तरं भाववाच्यम्। स्पष्टमस्ति वा? कर्तरिवाच्यं नाम किं वक्तुं शक्नुवन्ति? यत्र कर्ता प्रधानं भवति। कर्तृपदं कस्यां विभक्तौ भवति? प्रथमा विभक्तौ भवति। सत्यं। द्वितीयः नियमः कः भवितुमर्हति? कर्तारम् अनुसरति। तृतीयः नियमः कः भवितुमर्हति? कर्मणि द्वितीया विभक्तिः भवति इति। कर्तृवाच्यं यत् वाक्यं भवति, कर्तृवाच्ये तस्य केचन नियमाः सन्ति। अत्र भवन्तः द्रष्टुमर्हन्ति कर्तरिप्रयोगे के नियमाः भवन्ति। प्रथमं नियमं कृपया वदन्तु। कर्तरिप्रयोगे प्रथमा विभक्तौ भवति। द्वितीयं द्वितीया विभक्तौ भवति। यदि कर्मपदम् अस्ति तदानीं तत्पदं कस्यां विभक्तौ भवति? द्वितीया विभक्तौ भवति। लेखनं मास्तु, केवलं पश्यन्तु, लेखनेन प्रयोजनं नास्ति। तृतीयं किमस्ति? कर्तृपदस्य वचनपरिवर्तनेन पुरुष परिवर्तनं भवति। स्पष्टमस्ति? अग्रे अस्ति कर्मवाच्यं भवति एकं। कर्मणि प्रयोगे के नियमाः भवन्ति? कर्तृपदं तृतीया विभक्तौ भवति। कर्तृपदं कस्यां विभक्तौ भवति? तृतीया विभक्तौ भवति। कर्मपदं प्रथमा विभक्तौ भवति। सत्यं। भवति। सत्यं। कर्मणि प्रयोगे कर्मपदानुसारं किं भवति? क्रियापदस्य पुरुषः वचनं च भवति इति स्पष्टमस्ति। अग्रे कानिचन वाक्यानि भावे भवन्ति, भाववाच्ये। तत्र के नियमाः भवन्ति? कर्तृपदं कस्यां विभक्तौ भवति? तृतीया विभक्तौ भवति। स्पष्टम्? अग्रे किमस्ति? क्रियापदं सर्वदा प्रथम पुरुषैक वचने भवति। अयं नियमः वस्तुतः अस्माभिः अत्यन्तं दृढ़तया स्मरणीयः। तत्र क्रियापदं कस्मिन् पुरुषे भवति? प्रथम पुरुष एक वचने एव भवति। अग्रे वयम् उदाहरणानि द्रक्ष्यामः, उदाहरणानि पठिष्यामः। अत्र कश्चन प्रत्ययः एकः एव दर्शितः अस्ति। भावे अनेके प्रत्ययाः भवन्ति, किन्तु ता प्रत्ययः यः भवति सः वस्तुतः कस्मिन् लिंगे प्रयुज्यते? नपुंसक लिंगे प्रयुज्यते। यथा मया हसितं, मया रुदितं, अनेन प्रकारेण मया शयितं, मया खादितं, अनेन प्रकारेण सामान्ये नपुंसके एव प्रयोगाः भवन्ति। अस्तु, एते नियमाः सन्ति, केचन नियमाः सन्ति। एतान् नियमान् वयं जानीमः एव। इदानीम् अग्रे कानिचन वाक्यानि प्रदत्तानि सन्ति। तानि वाक्यानि भवन्तः किं कुर्वन्ति? परिवर्तयन्ति, इत्युक्ते अनुवादं कुर्वन्ति। स्पष्टं? भवतामेव अत्र क्रमः भविष्यति।
अहम् इतः एतत् मैक् दास्यामि, अनन्तरं भवन्तः वदन्ति। स्पष्टम्? प्रथमम् अस्ति, पठन्तु एकवारं। वे दोनों बातें करते हुए घर जा रहे हैं। अत्र कर्तृपदं किमस्ति? वे दोनों। कर्तृपदं किमस्ति? क्रियापदं किमस्ति? जा रहे हैं, किन्तु एकम् इतोपि अस्ति, किमपि कुर्वन्ति, अन्यदपि कुर्वन्ति, वार्तां कुर्वन्ति, बातें कर रहे हैं और जा रहे हैं, बातें भी कर रहे हैं और जा भी रहे हैं। तो कितने काम कर रहे हैं वो? 2 काम कर रहे हैं। तो कथम अत्र अनुवादः भविष्यति? वदन्तु, एकः वदतु कश्चन। भवान् उत्थाय वदतु कृपया, महोदय उत्थाय वदतु। वदतु वदतु। वार्तां कृत्वा गृहं गच्छन्तौ स्तः। सम्यक् अस्ति वा? अन्यः कश्चन वदतु, भवान् वदतु। वे दोनों पूर्वं वदतु। वे दोनों इत्यस्य संस्कृतं किम्? तौ। बातें करते हुए वार्तां कुर्वन् अस्ति खलु, किन्तु कति स्तः? 2। तर्हि किं पदम् आगच्छेत्? कुर्वन्तौ। तौ वार्तां कुर्वन्तौ गृहं गच्छन्तः न गच्छतः। इदं वाक्यं शुद्धम् अस्ति। भवान् किम् उक्तवान् आसीत्? वार्तां कृत्वा। कृत्वा इत्युक्ते वार्ता सम्पूर्णा, किन्तु अत्र किं लिखितमस्ति? करते हुए। इदं वाक्यम् अस्माभिः साधु। द्वितीयं वाक्यमस्ति, हम सब उद्यान में घूम रहे हैं। भवान् वदतु। वयम् उद्याने विचरामः। वयम् उद्याने विचरामः। और कौन सा क्रियापद हम प्रयोग कर सकते हैं इसमें? भ्रमामः। तृतीयं किमपि कर्तुं शक्नुमः वा? वयम् उद्याने भ्रमणं कुर्मः, एतदपि भवितुमर्हति। अन्यत् चतुर्थं वाक्यं अटामः। अन्यत् अन्यत् किमपि भवितुमर्हति वा? अस्तु, अनेन प्रकारेण वयं तत्र अटनार्थे अथवा भ्रमणार्थे ये के अपि धातवः सन्ति तेषां वयं प्रयोगं कर्तुम् अर्हामः। अग्रे तृतीयं, भवान् वदतु। गर्मी के मौसम में बारिश हो रही है। भवती वदतु, भवान् वदति वा? वदतु। ग्रीष्मकाले वर्षा भवति। वर्षा भवति। इदं वाक्यं शुद्धम् अस्ति वा? भवान् वदतु। ग्रीष्मकाले वर्षा वर्षति। वर्षा वर्षति। इदं वाक्यं शुद्धं। वर्षा शब्दः कस्मिन् वचने अस्ति? जानन्ति वा? सर्वदा बहुवचने भवति। वृष्टि तो एकवचने भवति, किन्तु किं भवति? ग्रीष्म ऋतौ वर्षाः भवन्ति, अथवा वृष्टिः भवति, अथवा वृष्टिः जायते। वदतु, अत्र कर्तृपदं किमस्ति? वर्षा। वर्षा अत्र कर्तृपदम् अस्ति। क्रियापदं किमस्ति? भवति। कथं करिष्यति वदतु? कथं भविष्यति? वृष्टि जायमाना अस्ति इति वक्तुं शक्यते। अस्तु, चतुर्थं वाक्यं, वह अपने मित्रों के साथ प्रसन्न है। भवती वदतु। कर्तृपदं किम् अस्ति? पूर्वं वदतु। वह। क्रियापदं किम् अस्ति? प्रसन्नः। प्रसन्न क्रियापद अस्ति वा? अस्ति क्रियापदम् अस्ति।
अस्ति अस्ति क्रियापदमस्ति। अस्तु वदतु। सः स्व मित्रेण सह प्रसन्नः मित्रो इति लिखितमस्ति। मित्रैः सह प्रसन्नः अस्ति अस्ति प्रसन्नः अस्ति अस्ति। अन्यत् प्रकारः भवितुमर्हति वा अस्य वाक्यस्य? हाँ? मुदितः सम्पूर्णं वाक्यं वदतु। मुदितः अस्ति। अस्तु एतद् वाक्यमस्ति कस्मिन् वाच्ये अस्ति? कर्तरि। भवान् परिवर्तनं कर्तुं शक्नोति कर्मणि? तेन इत्युक्ते सः इत्यस्य परिवर्तनं तेन। अग्रे सहयोगे तृतीया एव भवति। हाँ। अस्ति इत्यस्य किं परिवर्तनं भविष्यति? भूयते। प्रसन्नः इत्यस्य किं परिवर्तनं भविष्यति? पश्यते एतदेव हाय् इति अस्ति अतः अस्ति इति स्वीकरणीयम् इति संस्कृतप्रकृतिः न वदति। हिन्दी प्रकृतिरस्ति प्रसन्नः। अत्र तिङन्तं स्वीकरोतु। इदानीं यथा महोदय उक्तवान् हाय् इत्युक्ते अस्ति। अस्ति इत्युक्ते किं? भू धातु आगच्छति, भाववाच्यं भविष्यति। एतत् भाववाच्यमस्ति वा कर्मवाच्यम्? एतत् खलु अस्माकं चिन्तनं। हाँ वदतु। मुद्यते। हाँ मुद्यते। पुनः वदतु। तेन मित्रैः सह मुद्यते। हाँ सम्यक्। अतः अस् क्रियापदस्य अत्र ग्रहणमेव। अग्रे हाँ भवान् राजकिशोर भवान् वदतु। राजकिशोर झा। मामा ने कहा वो कल दिल्ली जाएगा। मातुलः एका एव मामा अस्ति। हाँ मातुलः उक्तवान् यत् श्वः देहल्यां गच्छामि गमिष्यामि। न मामा ने कहा वह सह गमिष्यति। सः दहल्यां भवति वा दहलीं भवति? किं भवन्तः किं वदन्ति? दहलीं गमिष्यति। मातुलः उक्तवान् यत् सः श्वः दहलीं गमिष्यति इति अस्ति खलु? स्पष्टम्। अत्र क्रियापदं गमिष्यति। अन्यत् अन्यत् क्रियापदं किमस्ति? कः इति। अत्र उक्तवान्। उक्तवान् इति क्रिया अस्ति वा? उक्तवान् इति क्रियापदमस्ति वा? संस्कृतदृष्ट्या वदतु। तिङन्तम् अस्ति वा? कृतन्तं वा तिङन्तं वा? तद् कृतन्तमस्ति। तिङन्तं पदं किं भविष्यति वदतु? तिङन्ते वदतु। हाँ अकथयत्। सम्यक् अस्ति। वदतु इदानीं सम्पूर्णं वाक्यं वदतु। अकथयत् गमिष्यति। स्वः शब्दशः अनुवादः। सः श्वः देहलीं गमिष्यति। अस्तु भविष्यति। हाँ भवान् वदतु। तुम सब खूब उन्नति करो। यूयम खूब खूब ऐसा कहते। तुम सब खूब उन्नति करो। हाँ एवं शब्दान् स्वीकुर्वन्ति चेत् कष्टम् अनुभवन्ति।
अनुवादः अपि अशुद्धः भविष्यति। कः कर्तुं शक्नोति अत्र उपसर्गेण धातुं योजयन्ति चेत् उपसर्गबलेन धातोः भूभर्तोऽपि आगमिष्यति। हाँ भवान् वदतु बहु उन्नतिं प्राप्नुवन्ति। प्राप्नुवन्तु यूयं यूयम् अस्ति खलु अन्यत् यूयम् इति कस्मिन् पुरुषे अस्ति? मध्यमपुरुषे। क्रिया अपि मध्यमपुरुषे। कः लकारः? कः लकारः? करो इति लोट् लकारः। हाँ तर्हि किं वाक्यं भविष्यति? पूर्वं कर्तृपदं वदतु यूयम् अनन्तरं मध्ये किम् अस्ति? हाँ हाँ बहु इति यत् पदम् अस्ति एतस्य स्थाने अन्यत् पदं किं भवितुम् अर्हति? प्रोन्नति बहु हाँ भवती वदतु यूयं प्रगतिं कुरुत ना प्रगतिं तो उन्नति के लिए आ गया प्रोन्नतिं कुरुत अस्तु हाँ अन्यत् किमपि भृशम् इत्यस्य को अर्थः भवति भृशम् इत्यपि पदम् अत्र योक्तुं शक्यते अस्तु यूयम् उन्नतिं कुरुत प्रोन्नतिं कुरुत भृशं प्रोन्नतिं कुरुत करोतु कुरुतां कुर्वन्तु कुरु कुरुतं कुरुत लोट लकारे करणीयम् अस्ति। चिकित्सक रोगियों की देखभाल करते हैं। हाँ महोदय भवान् वदति वा? चिकित्सकः रोगिणां सेवां करोति। हाँ किन्तु अत्र है इति अस्ति खलु चिकित्सकाः रोगिणां सेवां कुर्वन्ति। सेवां कुर्वन्ति यदि कुर्वन्ति इति पदं न योजयामः तर्हि किं भवितुम् अर्हति? भवती वदति वा? सेवन्ते के सेवन्ते? चिकित्सकाः कान् सेवन्ते? इदानीम् अत्र किं भविष्यति? की इत्यस्य किं भविष्यति? यदि सेवन्ते इति पदं योजयामः तर्हि मध्ये किं पदं? रोगिणाम् अथवा अन्यत् किमपि पदं? रोगिणः। इदानीम् अत्र रोगी इति कर्मपदं भविष्यति तर्हि वदन्तु चिकित्सकाः रोगिणः सेवन्ते एतस्य परिवर्तनं कुर्वन्तु। भवान् वदतु भवती वदतु। चिकित्सकाः रोगिणः सेवन्ते इति वाक्यम् अस्ति कर्तरि एतस्य कर्मणि किं स्वरूपं भविष्यति? चिकित्सकैः रोगिणः सेव्यन्ते साधु अस्तु सर्वे अन्तिमवाक्यं लिखन्तु। अत्र इदानीं भवन्तः सर्वे रोगिणः इति कर्तृवाच्येपि प्रयुक्तः कर्मवाच्येपि प्रयुक्तः का विभक्ति? विभक्तिभेदः अस्ति वा समान विभक्तिः अस्ति? कर्तरि का विभक्ति? द्वितीय विभक्ति कर्मणि प्रथमा अस्तु साधु वचनं अन्यत्र इदं रूपं कुत्र भवति? प्रथमा विभक्ति बहुवचने भवति अनन्तरं द्वितीया विभक्ति बहुवचने भवति पंचमी विभक्ति पंचमी षष्ठी बहुवचने एकवचने अस्तु सैनिक देश की रक्षा के लिए तत्पर हैं। भवती उत्थाय वदतु भवान् वदतु भवान् एकमपि वाक्यं न उक्तवान्। सैनिकाः देशस्य रक्षणार्थं तत्पराः विभक्ति रूपं वदति। सैनिकाः देशस्य रक्षणार्थं तत्पराः विभक्ति रूपं वदतु। रक्ष शब्दस्य
रक्षा के लिए देशस्य इति वा वदतु रक्षा के लिए इत्यत्र किं भविष्यति तद् वदतु विभक्ति हाँ विभक्ति का के लिए अत्र का विभक्ति होगी? चतुर्थी कथं वदतु शब्दस्य चतुर्थी एकवचने क्यों? रक्षाय हाँ तर्हि वाक्यं वदतु सैनिकाः देशसेवायै तत्पराः सन्ति अथवा भवन्ति अथवा वर्तन्ते किमपि वक्तुं शक्यते एतानि सर्वाणि अपि वाक्यानि इदानीं कर्तरी एव सन्ति मैं रोज घूमने के लिए तैयार हूँ घूमता नहीं हूँ लेकिन तैयार हूँ बोलिए हाँ भवान् वदतु अस्मि अस्तु अत्र अन्यत् भ्रमणार्थम् इत्यत्र अन्यत् किं पदं भवितुमर्हति भ्रमणाय अन्यत् किं पदं भवितुमर्हति भ्रमितुं केवलं भ्रम इत्यत्र अन्यत्र ये केऽपि धातवः सन्ति तान् अपि वयं हम रोज साथ में पढ़ाई करते हैं हाँ एक भवती वदतु हाँ सार्धं पठामः अन्यत् किं भवितुमर्हति समं पठामः अन्यत् अत्र सार्धं समम् इत्यस्य प्रयोगे सहयुक्ते अप्रधाने इति तृतीयं कुत्र भवति केन सार्धं कैः सार्धं तन्न उक्तवती तन्न दृश्यते केवलं सार्धं वदति चेत् अर्धेन सहितम् इत्यपि भवति अर्थः सार्धं पठामि हाँ भवान् वदतु राजकिशोरस्य पुरतः अस्ति अहम् इत्यत्र अहम् अस्ति अहम् वयं प्रतिदिनं सहायेन पठामः सहायेन पठामः भवान् वदतु साकं पठामः सर्वदा शब्दस्य अनुवादं मा करोतु अर्थांतरं मिलकर पढ़ते हैं साथ पढ़ते मतलब क्या है मिलकर पढ़ते अस्तु एतस्य परिवर्तनं करोतु उपविशतु वयं नित्यं मिलित्वा पठामः इति भवती वाक्यम् उक्तवती एतस्य कर्मणि परिवर्तनं करोतु वयम् इत्यस्य स्थाने का विभक्ति अस्माभिः प्रतिदिनं पूर्वं मिलित्वा इति उक्तवती अस्ति मिलित्वा पठ्यन्ते कथं भविष्यति पठ्यते अस्माभिः प्रतिदिनं मिलित्वा पठ्यते अस्तु मिलित्वा इति स्थाने सम् इति उपसर्गं स्वीकृत्य यवन्तमिति अभिधातु नास्ति अन्यत् किं भवितुमर्हति यस्मिन् अर्थे संयुज्य तद् योजना वयं संभूय नित्यं पठामः अस्माभिः संभूय नित्यं पठ्यते स्पष्टम् अस्तु कोशज्ञानं शब्दज्ञानम् अर्थज्ञानं सर्वमपि आवश्यकम् अनुवादः इदानीं अत्र लकारः परिवर्तिष्यते इत्युक्ते एतत् सर्वं किञ्चित् ध्यानेन पठित्वा वयम् अनुवादं कुर्मः हाँ वदन्तु किं वाक्यं लिखितमस्ति चाहिए हाँ कः वक्ष्यति भवती वदतु अस्माभिः संस्कृतस्य प्रचारः कर्तव्यः इत्यत्र किं तिङन्तं पदमस्ति वा तिङन्त पदं किं भविष्यति
हाँ कुर्यात् कथं भविष्यति कुर्यात् क्रियते कथं भविष्यति क्रियते तु लटि भवति हाँ उपविशतु भवती वदतु किं नाम अस्ति हाँ भवती कुर्युः कथं भविष्यति भवती चिन्तयतु अस्माभिः किमस्ति संस्कृतस्य प्रचारः अक्री धातु अस्ति एतस्य यदि कर्मणि परिवर्तनं भवति तर्हि किं रूपं भवति पूर्वमेतत् चिन्त्यताम् यथा पठ पठति पठ्यते लिखति लिख्यते गच्छति गम्यते वदति उद्यते किं रूपं भवति उद्यते तथैव करोति इत्यस्य क्रियते क्रियते क्रियेते क्रियन्ते एतस्य यदि विधिलिङ्ग लकारे रूपं परिवर्त्यते तर्हि किं भवति क्रियेत किं भवति क्रिये इदानीं वाक्यं वदतु भवन्तः चिन्तयन्तु भवन्तः तद् रूपाणि न जानन्ति हाँ वदतु भवती वदतु क्रियेत अस्माभिः संस्कृतस्य प्रचारः क्रियेत सम्यक् उपविशतु हाँ कः वदति भवान् वदतु हाँ माइक माइक स्वीकरोतु माइक माइक ददातु माइक को चलाते रहिए माइक हाँ वदतु अरे ते चालयतु यूयं सर्वे नद्यां स्नानं। अब देखो एक वाक्य समझिए कि यहाँ पर सब लिखा हुआ है तो सर्वे बोलने की जरूरत नहीं है क्योंकि तुम कहने से ही सबका ज्ञान हो रहा है कि नहीं हो रहा है तो क्या बोल देना चाहिए केवल यूयम नदी में इत्यत्र का विभक्ति सप्तमी विभक्ति एक वचनम नद्याम नद्याम अस्ति तर्हि धातु का अस्ति स्ना धातु अस्ति श्ना पौचे रूपम कथम भवन्ति स्नाहि स्नातम स्नात हाँ स्मरति भवान् रूपाणि कथम भवन्ति लोटी रूपाणि स्नातु तर्हि यूयम् इति मध्यम पुरुषस्य यूयम् इत्यत्र किं वचनं बहुवचनं तर्हि क्रियापदं कस्मिन् वचने बहुवचने तर्हि किं क्रियापदं स्नात वदन्तु किं कठिनमस्ति एतस्य परिवर्तनं करोतु कर्मणि अथवा भावे करोतु स्ना धातु कीदृशः धातु अस्ति सकर्मकः अकर्मकः सकर्मकः कथम् अस्ति वदतु भवान् परिवर्तनं करोतु कः करोति परिवर्तनम् अनेन ज्ञायते वयं कर्मणि वाक्यानि परिवर्तनं कर्तुम् असमर्थाः भवान् वदतु युष्माभिः स्नीयते कथं भविष्यति अत्र लोटी अस्ति स्नीयते तु लटी अस्ति स्नीयताम् वदन्तु एकवारं सर्वे वदन्तु युष्माभिः नद्यां स्नीयताम् स्पष्टम् अस्तु अग्रे वदन्तु वैज्ञानिक शोध कर रहे हैं हाँ कुर्वन्तः कुर्वन्ति अनेनपि कर रहे एतस्य ज्ञानं भवति कुर्वन्ति कथं वदन्ति वैज्ञानिकाः प्रतिदिनं
नए नए कैसे बोलेंगे? नूतना, हाँ, अन्वेषणम की जगह शोध के लिए क्या बोल सकते हैं? अनुसंधानम कुर्वन्ति। शोध धातु भी इसी के लिए ही है। शोधयति, शोधयता, शोधयन्ति। यदि क्री धातु का प्रयोग नहीं करते तो क्या बोलेंगे? शोधयन्ति। हाँ, वैज्ञानिकाः प्रतिदिनं नूतन नूतनं शोधयन्ति अथवा नूतनानि शोधयन्ति। अनेन प्रकारेण अपि भवितुमर्हति। अथवा नूतनान् शोधान् कुर्वन्ति, अयम् अर्थः भवितुमर्हति। अस्तु, इसको बदलेंगे तो बदलिए। वैज्ञानिकैः प्रतिदिनं, अब नूतनान् शोधान् कुर्वन्ति इति द्वितीया अस्ति खलु, तत्र का विभक्ति भविष्यति? प्रथमा। तर्हि नूतनान् अथवा नवान् एतस्य स्थाने किं भविष्यति? नूतनाः। शोधान् इत्यस्य स्थाने शोधाः क्रियन्ते। नूतन की जगह पर नवा ऐसा प्रयोग भी कर सकते हैं। नव शब्द नए के लिए ही है। नवान् शोधान् कुर्वन्ति, नवाः शोधाः क्रियन्ते। अनेन प्रकारेण वयं परिवर्तनं कर्तुम् अर्हामः। हाँ, वदन्तु। की गई, करते ना नेता लोग घोषणा। हाँ, वदतु। अरे माइक ददातु, माइक तस्मै तस्यै। हाँ, भवती वदतु। हाँ हाँ, भवती वदतु। उत्तिष्ठ। पूर्वम् अत्र कर्तृपदं किमस्ति? नेताओं के द्वारा सभाओं में अनेक घोषणाएं की गई। अत्र कर्तृपदम किम अस्ति? नेता। नेता, अत्र नेता इत्यत्र नेता इत्यस्य रूपाणि कथं भवन्ति? अत्र प्रातिपदिकं किम् अस्ति? नेत्री। तर्हि कथं रूपाणि भवन्ति? सा वदेत्, भवती वदतु। भवती रूपाणि स्मरति? तर्हि वदतु। नेत्रीपदमस्ति, एतस्य पदस्य तृतीया विभक्ति बहुवचने किं रूपम्? नेताभिः। किं भविष्यति वदन्तु? नेतृभिः। किं? नेतृभिः। हाँ, नेताओं के द्वारा, इसके लिए एक पद आ गया नेतृभिः। सभाओं में इसमें क्या आएगा? सभाओं लिखा है, सभा नहीं लिखा है। सभासु, सब पकड़िए उसको। नेतृभिः सभासु। हाँ, की गई। हाँ हाँ, भवान् वदतु, भवान् अनुवादं जानाति। हाँ, वदतु। नेतृभिः सभासु अकारषु। अकारषु कथं भविष्यति? घोषणाः कृताः इत्यपि भवति, किन्तु तिङन्त पदं किमस्ति? अक्रियन्त। रूपाणि वदन्तु। अक्रियत, अक्रियेताम्, अक्रियन्त। अक्रियथाः, अक्रियेथाम्, अक्रियध्वम्। अग्रे अक्रिये, अक्रियावहि। अनेन प्रकार रूपाणि यदि न स्मरन्ति तर्हि अस्माकं कृते अनुवादे कष्टम् अस्ति। अतः कृपया शब्दरूपाणि, धातुरूपाणि पंचसु लकारेषु कृपया स्मरन्तु। भवान् अपि न स्मरति, पृच्छतु। हाँ, शीघ्रं शीघ्रं वदन्तु।
हाँ हाँ भवती उत्तिष्ठतु। हाँ लेख शब्दः कस्मिन् लिङ्गे अस्ति? पुल्लिङ्गे। लेखानि कथं भविष्यति तर्हि? हाँ तर्हि पुनः वदन्तु। लेखकैः अनेकाः कथं भवति? अनेके लेखाः अलिख्यन्त। लेखकैः अनेके लेखाः अलिख्यन्त। अस्तु अग्रे। वदन्तु। क्रीडकाः क्रीडायाम् अत्यन्तं रुचिं प्रदर्शयन्ति। इदं वाक्यं किमस्ति? शब्दशः अनुवादः अस्ति। यदि शब्दशः अनुवादः लभ्यते चेत् सः अनुवादः कर्तव्यः, किन्तु तत्र अन्ये अपि उपायाः चिन्तनीयाः। भवान् वदतु। भवान्। वयम् अत्र कर्तृपदं किमस्ति? हम सभी। तो हम सभी में क्या आ जाएगा? वयम। कम से कम। न्यूनम अति न्यूनम की जगह क्या बोलते हम? न्यूनाति न्यूनम इति प्रयोगम कुर्मः। किन्तु अन्यत् पदम अत्र किं भवितुम् अर्हति? तदपि अस्माभिः अन्वेष्टव्यम्। चतस्रान् भाषान् कथं भविष्यति? वदतु। भवान् वदतु। कथं रूपाणि भवन्ति? चतस्रः चतस्रः चतस्रिभिः चतस्रिभ्यः। तो चलिए चतस्रः। चतस्रः भाषान्। भाषा इत्यस्य रूपाणि वदतु। भाषा। तर्हि भाषान् न भवति तर्हि कथं? भवान् भाषान् वदति स्म। भवति तदैव यद् भवति तदैव वदतु। जानीमः। सत्यं। वयं न्यूनातिन्यूनं चतस्रः भाषाः जानीमः। एतस्य परिवर्तनं करोतु। जाने लिखा है तो जानीमः की जगह क्या हो सकता है? जाने मतलब हमको जाननी चाहिए, इस अर्थ में। नहीं, जानीयाम। ऐसा क्या बोलेंगे हम? जानीयाम। जानीयात, जानीयाताम, जानीयुः। तो उत्तम पुरुष बहुवचने किं रूपं भवति? जानीयाम। वयं न्यूनातिन्यूनं चतस्रः भाषाः जानीयाम। एतस्य परिवर्तनं करोतु। ज्ञाये ज्ञाये रन। स वदति ज्ञाये, भवान् वदति रन। भवान् जानाति वा सः किं कृतवान्? किञ्चित् सपोर्ट् कृतवान्। भवान् वदतु ज्ञायरन् कस्य पुरुषस्य रूपम् अस्ति? विधिलिङ्ग् लकारे तु अस्ति। प्रथम पुरुषे, उत्तम पुरुषे, मध्यम पुरुषे, बहुवचने। एकवचने किं रूपम् अस्ति? ज्ञायेत। सम्यक् अस्ति। भवान् जानाति, चिन्ता मास्तु, भविष्यति। अग्रे किम् अस्ति? तुम दोनों भोजन कर सकते हैं। तुम दोनों भोजन कर सकते हैं।
माइक माइक ददातु कः वदति हा एतस्मै महोदयाय ददातु भवतः अग्रे अस्ति भवान् वदतु महोदय शीघ्रं वदतु समयः नास्ति इवां भोजनं कर्तुं शक्नुतः शक्नोषि शक्नुतः शक्नुत साधु साधु उपविशतु हाँ एतस्य परिवर्तनं करोतु तुम दोनों इत्यस्य किं भविष्यति युवाभ्यां भोजनं कर्तुं भोजनमस्ति अतः कर्तुं किं भविष्यति हाँ तत्र शक्नुतः आसीत् तत्र किं भविष्यति शक्यते हाँ युवाभ्यां भोजनं कर्तुं शक्यते साधु हाँ हम दोनों फलों को धोएंगे वदन्तु हाँ हाँ वदतु भवती वदतु माइक ददातु माइक माइक चालनीयमस्ति अग्रे अग्रे आवां फलानि प्रक्षालयिष्यावः आवां फलानि प्रक्षालयिष्यावः अस्तु साधु अस्ति एतस्य परिवर्तनं करोतु आवाभ्यां फलानि भवती तत्र उक्तवती प्रक्षालयिष्यावः अत्र ते योजयतु प्रक्षालयिष्यते प्रक्षालयिष्येते प्रक्षालयिष्यन्ते अत्र कर्मपदं किम् आसीत् फलानि तत् कुत्र गच्छति प्रथमा विभक्तौ तर्हि फलानि प्रथमा विभक्तौ फलानि एव अस्ति अत्र कर्तृपदम् इदानीं किम् अभवत् फलानि तर्हि क्रियापदं बहुवचनं कस्य पुरुषस्य प्रथमपुरुषस्य तर्हि किं रूपं भविष्यति तर्हि सम्पूर्णं वाक्यं वदतु आवाभ्यां फलानि प्रक्षालयिष्यन्ते साधु अभवत् सम्यक् पांडवों के द्वारा वनों में घूमा गया हाँ एक वन में नहीं वन वन घूमे होंगे पांडव हाँ भवान् भवान् मास्तु एकं किं सकृदपि यया अथवा येन न उक्तं भवान् भवती वदतु भवत्याः समीपे या अस्ति किं नाम अस्ति वदतु मीनाक्षी पाण्डवैः वनेषु भ्रमणं कृतम् भ्रमणम् अकुर्वन् के पाण्डवाः भवती पाण्डवैः वदति अत्र तु पाण्डवैः वनेषु किं भविष्यति क्रियापदं वदन्तु सर्वे वदन्तु हाँ किं भविष्यति वदन्तु अभ्रम्यत किं भविष्यति अभ्रम्यत हाँ लेकिन पांडवों के द्वारा वन घूमे गए वनों में नहीं घूमा गया कि वनी घूमे गए तरी किं रूपं भविष्यति वाक्यं भवितुम् अर्हति खलु हाँ अस्तु उपविशतु हाँ जल्दी जल्दी सब मिलकर के बोलना है सबको
कौन कौन बोलेंगे जल्दी से? हाँ, भारत देश की आजादी में बहुत लोगों ने बलिदान दिए। हाँ, भारत देश की तो भारत देशस्य, अच्छा स्वतंत्र आजादी में लिख दिया यहाँ पर, मान के चलिए, और के लिए होता तो अब आप आजादी में इसको सप्तमी में पकड़ रहे हैं सब, तो क्या करेंगे बताइए? इसलिए कहा कि मक्षिका के स्थान पर मक्षिका अनुवाद, ऐसा शिक्षा शास्त्र में बताते हैं। ऐसा मक्षिका बात नहीं करना है, जो शब्दशः अनुवाद का मतलब भाव आना चाहिए। कल कह रहे हैं ना, मूल का मूला भेद। हाँ, स्वतंत्रतायै नैके जनाः बलिदानम आत्मसमर्पणम समर्पणम, आत्मसमर्पण तो सरेंडर करना भी होता है। हाँ, आत्माहुतिम दत्तवन्तः। क्रियापदम किं भविष्यति? तिङन्त पदम किं भवति? एतत् तु कृदन्तं पदम् अस्ति, कृदन्त पदम्। लंग लकारे लंगी वदन्तु, अददत् कथं भविष्यति? अददत् भविष्यति, अददत्, कुछ भी बोल रहे हो तुम। अददात, अदत्ताम, अददु किम भविष्यति? अददु। यदि हम, सुनिए ओ महोदय, यदि आत्मनेपदी में ले जाएंगे ना, दत्ते, तब कदाचित प्राददत ये रूप बनेगा, ठीक है। लेकिन अभी हम सामान्य रूप से परस्मैपदी का ही प्रयोग करेंगे, तो प्राददु। इसलिए धातु रूपों को याद होना बहुत जरूरी है। अग्रे अग्रे वदन्तु। हाँ, महापुरुषों के द्वारा यहाँ उपदेश किया गया। अत्र, अच्छा कैसे करेंगे? उपदेश किया गया, एक धातु है तिस धातु, जानते हैं आप? उपदिश्यते तो किया जा रहा है, इस अर्थ में आएगा। हैं? दिशा दिशत नहीं, उपादिश्यत ऐसा प्रयोग बनाइए। क्या रूप बनाएंगे? उपादिश्यत। महापुरुषै इह उपादिश्यत ऐसा ही बना सकते हैं, अथवा महापुरुषैः अत्र उपदेशः अक्रियत, अनेन प्रकारेण वयं कर्तुं शक्नुमः। हमारे देश नारियों का, हमारे देश में, ऐसा मान लीजिए, हमारे देश में नारियों का हमेशा सम्मान होता है। बोलिए, अस्माकं देशे नार्यः सम्मान्यन्ते, सीधा बता दीजिए। अस्माकं देशे नार्यः सम्मान्यन्ते, समझ में आ गई बात? हाँ, संस्कृत की उन्नति तभी संभव है जब सभी का प्रयास सामूहिक हो। हाँ, वदन्तु। संस्कृतस्य उन्नति तदैव संभवति सर्वेषां भवेत् इति क्रियापदम योक्तुं शक्नुवन्ति। आज के विद्यार्थी भारत का भविष्य तय करेंगे। अद्यतन विद्यार्थिनः भारतस्य भविष्यं तय करेंगे। निर्धारयिष्यन्ति, ऐसा निर्धारयिष्यन्ति अथवा निश्चेष्यन्ति, निश्चित करेंगे। कुंभ मेला दुनिया का सबसे बड़ा धार्मिक मेला साबित हुआ, माना ये वाक्य। हाँ, बताइए वाक्य, अनुवाद, अनुवाद कर्तव्य। हाँ, अस्तु अग्रे वदन्तु। भारत में कुछ लोग संस्कृत विरोधी बयान देते हैं।
हाँ, अरे एवमेव भवन्तः एकापि एकमपि वाक्यं तथा न वदति, एवमेव किम् अस्ति, सब कीर्तन जैसा कर रहे हैं। हाँ, भवती वदतु एतस्य उत्तरं। हाँ, किं नाम अस्ति भवत्याः? हाँ, हाँ, विवाह वदतु। माइक स्वीकरोतु, अत्र रिकार्डिंग भवति खलु। भारते केचन जनाः संस्कृतविरोधी वाक्यानि वदन्ति। वाक्यानि वदन्ति, अन्यत् किं भवितुम् अर्हति? संस्कृत विरोधी वाक्यानि वदन्ति इति शुद्धमस्ति वा? संस्कृत विरोधी न, इसको विरोधी की जगह ऐसा लगाना चाहिए, संस्कृत के विरोध में, ऐसा मानिए इसको। संस्कृतस्य विरोधे। अब संस्कृत विरोधे भी करेंगे तो भी समास हो जाएगा, हाँ, सामासिक पदी हो जाएगा। संस्कृत विरोधे वाक्यानि वदन्ति। वाक्यानि वदन्ति। बयान के लिए और कोई पद हो सकता है? वचनानि कथयन्ति, और अन्यत् गदन्ति वचनानि। बयान वचनानि इत्यस्य वाक्यानि। बयान के लिए क्या पद हो सकता है? हाँ, विचार तो विरोध में नहीं आते ना, विचार तो अच्छी चीज में आते हैं। जलपंते संस्कृत विरोधे जल्पनम कुर्वन्ति, ऐसा? हाँ, वक्तव्यम ये हो सकता है। क्या हो सकता है? किंचित सामीप्यम अस्ति। वक्तव्यम यच्छन्ति, वक्तव्यम कुर्वन्ति, ऐसा अनेन प्रकार। अस्तु, साधु। हाँ, हम अवश्य विश्व गुरु बनकर विश्व को दिशा दिखाएंगे। हाँ, वदतु शीघ्रं, समय नास्ति। वयम् अवश्यं विश्वगुरु, हाँ, विश्वम, हाँ, विश्वस्य मार्गदर्शनम करिष्यामः, ऐसा ही बोल सकते। किसी को विश्वास नहीं था कि दिल्ली की मुख्यमंत्री महिला होगी, बताइए। ऐसे वाक्य नहीं है कि रेडीमेड कहीं से भी उठा लिए हो वाक्य। हाँ, बोलिए। कस्यापि विश्वासः न आसीत्। हाँ, अस्तु। हाँ, भवान् वदतु शीघ्रं। हाँ, हाँ, देशस्याः मुख्यमंत्री महिला भविष्यति। अन्यत् किं भवितुमर्हति? अविश्वासे भ्रान्तः जनाः देहल्यां मुख्यमंत्री महिला भविष्यति इति। अग्रे कथं वाक्यं पूरयिष्यति भवान् वदतु। भवान् वाक्यमेव किं कृतवान् अनाशयत्। दहल्यां कश्चन अपि न विश्वसति स्म यत् महिला मुख्यमंत्री भविष्यति। अनेन प्रकारेण भवितुमर्हति वा? अस्तु। भारत में आज भी बहुत नदियां दूषित हैं। भारते अधुना अभी बहु नद्यां, क्या बोल रहे हैं?
बहव्यः नद्यः प्रक्षिप्ताः सन्ति। अच्छा, संति नहीं लगाएंगे तो क्या प्रयोग कर सकते हैं? अपने आप में एक दूषण करने के अर्थ में धातु है, उसका भी रूप चलता है दूषयति दूषयतः, जानते हैं? धातु पढ़ी नहीं होंगी तो कहाँ से जानेंगे। हाँ, भारत के प्रधानमंत्री सबका साथ, सबका विश्वास, सबका विकास चाहते हैं। चाहते हैं कि नहीं चाहते हैं? मोदी जी बोलते हैं बहुत बार, बोलिए, इसको संस्कृत का बनाइए वाक्य। सर्वेषां सहयोगः, सर्वेषां विश्वासः। अच्छा, एक जगह तो आपने कहा सर्वेषां सहयोगः, सर्वेषां विश्वासः, फिर कहा सर्वेषां विकासम इच्छन्ति। एक जगह द्वितीय लगा दी, एक जगह क्या बोलते हैं प्रथमा प्रथमा कर दिया। क्या होना चाहिए? तो सब जगह क्या लगाएंगे? द्वितीय लगाइए। सर्वेषां सहयोगम इच्छन्ति, सर्वेषां विश्वासम विकासम इच्छन्ति। स्पष्टमस्ति? अस्तु। अनेन प्रकारेण वयम् अनुवादं कर्तुं शक्नुमः। एतानि कानिचन वाक्यानि हिंदी भाषायाम् आसन्। अतः किमपि यदि गद्यं दीयते, गद्यस्य यदा अनुवादः कार्यते तदानीं तत्र के शब्दाः सन्ति, तत्र कानि कर्तृपदानि सन्ति, कानि क्रियापदानि सन्ति, तत्र अनुवादस्य शैली का स्यात्, एतस्मिन् विषये अत्यन्तम् अस्माभिः ध्यानं देयम्। अन्यथा वयम् उचितं पदं यदि तत्र न लिखामः तदानीम् अनुवादस्य किं भवति? अनुवादः नश्यति अथवा नङ्क्ष्यति। अस्मिन् विषये किञ्चित् सम्यक् अस्माभिः अवधातव्यं वर्तते। अग्रे पश्यन्तु, अत्र शीघ्रं शीघ्रं किञ्चित् पश्यामः। कर्तरि प्रयोगः, अनन्तरम् एतस्य कर्मणि। वदन्तु, बालकः पाठं पठति, किं स्यात्? बालकेन पाठं पठ्यते, पाठः पठ्यते। अग्रे लिखति, वाक्यं परिवर्तयन्तु, तया गीतं लिख्यते। अग्रे नमतः किं भविष्यति? भक्ताभ्यां देवाः नम्यन्ते, ते फले खादतः। ताभ्यां, अच्छा पहले तो ये वाक्य सही है गलत है? सही है। कैसे सही है बताओ? तौ फले खादतः, वो कह रहे तौ फले खादतः। स्त्रीलिंगे अस्ति, सा ते ताः, अतः क्रियापदं खादतः अस्ति। ते महिले फले खादतः, एक को आम का फल, एक को अमरूद का फल। नपुंसकलिंगे कः खादति, भवान् वदतु। एकमेव पदम् अस्ति, भवान् तं तत्पदं स्वीकृत्य वदतु। ताभ्यां फले खाद्येते स्तु। दुष्टाः दुर्गुणान् न त्यजन्ति। एतस्य किं भविष्यति? त्यक्षन्ते भविष्यति वा? त्यजन्ते, त्यज्यन्ते। दुष्टैः दुर्गुणाः। अहं त्वां सर्वदा नमामि। परिवर्तनं कुर्वन्तु, सर्वदा त्वमस्ति तर्हि नम्यसे। अग्रे पिता युवां पठितुं कथयति। ये वाक्य सही है? क्या कहना है आप लोगों का? सम्यक् अस्ति? तर्हि परिवर्तनं कुर्वन्तु। कथ्येते। अत्र वस्तुतः किम् अस्ति? द्वितीया विभक्ति द्विवचने अस्ति। अनन्तरं किं भविष्यति अत्र? परिवर्तनं। पित्रा युवां पठितुं कथ्येते। छात्राः युष्मान् पश्यन्ति।
यूयम अदृश्यन्ते कैसे होगा? अब यूयम अस्ति, अब यूयम जाते ही किस में चला जाएगा? मध्यम पुरुष बहुवचन में। हाँ, दृश्यत में। हाँ ठीक है, बहुत सुंदर। अध्यापक माम न कदापि ताड़यति, अध्यापकेन अहम न कदापि, अरे अहम अस्ति उत्तम पुरुषे ताड्डे। हाँ साधु। हाँ अग्रे वदन्तु। गुरुः आवां सर्वदा बोधयति, गुरुणा आवां सर्वदा, अरे बोध्यते कैसे होगा? रे आवाम अस्ति बोध्या बहे। बुद्धि देखो कहाँ जा रही है हमारी, अस्माकं बुद्धि तत्र न गच्छति। भगवान प्रथम पुरुषे गच्छति, अत्र प्रथम पुरुषं दृष्ट्वा अनन्तरम् उत्तरमपि तत्रैव ददाति। करेक्ट। गुरुणा आवां सर्वदा बोध्या वहे। विद्यार्थिनः अस्मान् पृच्छन्ति। बोलिए अंतिम। पृच्छामहे रे, पृच्छामहे पृच्छामहे। अस्तु, अनेन प्रकारेण भवन्तः अत्र बहूनि वाक्यानि अस्माभिः रचितानि सन्ति। अत्रापि भवन्तः द्रष्टुमर्हन्ति। जानाति इत्यस्य ज्ञायते, क्रीणाति क्रियते, बध्नाति बध्यते, ददाति दीयते, नयति नीयते। अनेन प्रकारेण किमस्ति? परिवर्तनं भवति। कुत्र परिवर्तनं भवति? कर्मणि। एतानि वाक्यानि एतानि क्रियापदानि सर्वाणि अपि सकर्मके भवन्ति। वाक्यानि कर्तरि, कर्तरि परिवर्तनम्। इदानीम् एतानि वाक्यानि कस्मिन् सन्ति? कर्मणि। एतेषां कर्तरि परिवर्तनं वयं कर्तुं शक्नुमः। सर्वप्रथमं तु अस्माभिः धातुरूपाणाम् अथ च शब्दरूपाणां सम्यक् अभ्यासः कर्तव्यः। अन्यथा यदि धातुरूपाणि अथ च शब्दाः न स्मर्यन्ते तदानीं वयम् अनुवादम् अपि कर्तुं न शक्नुमः। अतः पंचसु लकारेषु प्रायः रूपाणि स्मरणे भवेयुः। एतानि वाक्यानि सन्ति। एतानि वाक्यानि अपि भवन्तः एतानि क्रियापदानि आधृत्य नैकानि वाक्यानि भवन्तः रचयितुं शक्नुवन्ति। कर्तरि प्रयोगे भावे बालकः हसति तर्हि कर्तरि तत्र किं भावे कर्म तु न भवति, कर्मपदं न भवति। अतः साक्षात् किं क्रियते? कर्तृपदे तृतीया विभक्तिं संयोज्य अनन्तरं क्रियापदम्। बालकेन हस्यते, महिला रोदिति, महिलया रुद्यते, बध्वः लज्जन्ते, वधूभिः लज्जते। केवलं प्रथम पुरुष एकवचने एव रूपाणि भवन्ति। वृद्धाः शेरते, वृद्धैः शय्यते। अनेन प्रकारेण भवन्तः कर्तुम् अर्हन्ति। स्पष्टम्? एतानि सर्वाणि अपि क्रियापदानि अकर्मक क्रियापदानि सन्ति। स्पष्टम्? 25 क्रियापदानि अहं विलिख्य अत्र आगतवान् आसम्। एतानि सर्वाणि अपि क्रियापदानि अकर्मकाः। अत्र एतेषां भावे एव प्रयोगाः भवन्ति, अन्यत्र प्रयोगाः न भवन्ति। अस्तु, एते केचन श्लोकाः सन्ति, किन्तु इदानीं समयः नास्ति। अग्रे यदा अस्माकं कक्षा भविष्यति तदानीम् एतस्मिन् विषये चर्चा विधास्यति। अस्तु, धन्यवादाः। आगच्छन्ति वा? अपेक्षा अस्ति वा? निमेषद्वयमेव झटिति। इसको फोन करना पत्र आगच्छन्तु महोदय, तत्